प्रियव्रतस्य प्रियपुत्रभूताद् आग्निद्रराजादुदितो हिनाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमत्यमानः स्वयं जनिष्ये हमिति ब्रुवानः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायाम् अथ मेरुदेव्या त्वमंशतो भूर्ऋषभाभिधानः अलोकसामान्यगुणप्रभाविता शेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्षकृतादमर्षाद् ववर्षणास्मिन् अजनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेन व्यददात्सु वर्षं जितेन्द्रदत्तां कमनीं जयन्तीम् अदोद्वहन् आत्मरथाशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरदोग्रजन्मा न वा भवन् योगिवरान्नवान्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीदिस्तव शेषपुत्राः तपोबलाद् भूयमीयुः उक्त्वा सुदेप्योतमुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचचर्यां परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृष्णां महीमहीनात्मरसाभिलीनः शयूव्रतं गोमृगकाकचर्या चिरं चरन्नाप्यपरं स्वरूपं दवाहृदाङ्गकुटकाचले त्वं तापान्ममापाकुरुवातनाथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः।